वृषभो नमो नमः कुलालेभ्यः कर्मारे वृषभो नमो नमो निगादेभ्यः पुंजिषे वृषभो नमो नमः गानिभ्यो मृगाय वृषभो नमो नमः तुभ्यः स्वपति वृषभो नमो नमो भवाय चर्राय च नमः सर्पाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिगण्डाय च नमः कवर्तिने च पुत्रकेशाय च नमः सहस्राक्षाय च तदधन्वने च नमो गिरिशयाय च शिविविषाय च नमो मीढुषमाय च भूमते च नमो हर्षवाय च पावनाय च नमो बृहते च परगीयसे च नमो वृद्धाय च समृद्धे च नमो प्रियाय च प्रथमाय च नमः शवे च जिराय च नमः शीघ्राय च शिव्याय च नमः ऊर्म्याय च ध्वन्याय च नमो नादेयाय च दिव्याय च नमो जेषाय च गणेशाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च पुण्याय च नमः सौभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः लोक्याय च वसन्याय च नमो वर्जाय च खल्याय च नमो पन्याय च दक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः शुभेणाय च श्रुताय च नमः शूराय च वेदिने च नमो बिल्मिने च कवचिने च नमो पर्मिणे च परुद्रिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुयाय च हरण्याय च नमो